ఓం శ్రీ పరమాత్మనే నమః. దామోదరాష్టకము. నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే భ్రాజమానం యశోదాభియోలోకలాధావమానం పరామృష్టమత్యంతతో ధృత్య గోప్యా रुदन्तं मुहुर्नेत्रयुग्मं मृजन्तं कराम्भोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकम्पत्रिरेखाङ्ककण्ठा स्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्तमाख्यापयन्तम् तदीयेषिताग्नेषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शेतावृत्तिवन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपीह इदन्तेव पुर्नाथ गोपालबालं सदा मे मनस्या विरास्तां किमन्यैः इदन्ते मुखाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैस्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्तधरं मे मनस्या विरास्ताम् अलं लक्षलाभैः नमो देवदामोदरानन्तविष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नं कृपादृष्टिवृष्ट्यातिदीनं बतानो गृहाणेश माम् अग्नमेध्यक्षिदृश्यः कुबेरात्मजो बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्तेऽस्तु दाम्ने स्फुरद्दीप्तिधाम्ने त्वदीयोदरायाथ विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नमोऽनन्तलीलाय देवाय तुभ्यम्. इति श्रीमद्पद्मपुराणे श्रीदामोदराष्टकं सम्पूर्णम्. हरिः ओं. श्रीगुरुभ्यो नमः. श्रीकृष्ण शरणं मम.